शशि वैश्वानरमयीं निषण्णां षण्णामप्युपरि कमलानां तव कलां महापद्माटव्यां मृदितमलमायेन मनसा महान्तः पश्यन्तः दधति परमानन्दलहरीं भवानि त्वं दासे मयि नितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानि त्वं इति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवी मुकुन्द ब्रह्मेन्द्र स्फुटमकुट नीराजित पदा त्वया हृत्वा वामं वपुर परितृप्तेन मनसा शरीरार्धं शम्भोः अपरमपि शङ्खे हृतमभूत् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यानम्रं कुटिलशशिचूडालमकुटं जगत्सूते धाता हरिरवति रुद्रक्षपयते तिरस्कुर्वन्नेतत् स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिदम् अनुगृह्णाति च शिवः तवाज्ञाम् आलम्ब्य क्षणचलितयोः भ्रूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजात् पूजात् चरणयोर्या विरचिता तथा हि त्वत्पादो द्वहन मणिपीठस्य निकटे स्थिता हि ते शश्वन् मुकुलित करोतं समकुटाः विरिञ्चि पञ्च त्वं व्रजति हरिराप्नोति विरतिम् विनाशं कीनाशो भजति धनदो याति निधनं वितन्द्रे माहेन्द्रे विततिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्पशिल्पम् सकलमपि मुद्रा विरचना गतिप्रादक्षिण्य क्रमणम् अशनाध्याहुतिविधिः प्रणामः संवेशः सुखमखिलम् आत्मार्पणदृशा सपर्यापर्यायः तव भवतु यन्मे विलसितम् सुधामपि आस्वाद्य प्रतिभयजरा मृत्युहरिणीं विपद्यन्ते विश्वे विदिशतमखाद्यादिविशदः करालं यत्क्ष्वेलं कबलितवतः कालकलना न शम्भोः तन्मूलं तव जननि ताडङ्कमहिमा किरीटं वैरिञ्चं परिहर पुरः कैटभविदः कठोरे कोटीरे स्खलसि जहि जम्भारि मकुटं प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनं भवस्याभ्युत्थाने तव परिजनोक्तिः विजयते स्वदेहोद्भूताभिः घृणिभिः अणिमाध्याभिः अभितः निषेव्ये नित्ये त्वाम् अहमिति सदा भावयति यः किमाश्चर्यं
तस्य त्रिनयन समृद्धिं त्रिनयतो महासंवर्ताग्निः विरचयति नीराजन विधि।